हरिः देवानां च गुरुः सर्व देवरूपो नमस्कृताः। निगमागमचारी च कृष्णगम्यः स्वयं जसाः नारायणो नराणां च लोकानां प्रभुरुत्तमः जीवानां परमात्मा च जगद्वन्द्यः परोजमाः भूतवासी परोक्षश्च सर्ववासी चराश्रयः। भागीरथी मनोबुद्धिर्भव मृत्युः परिस्थिताः संसार प्राणैः प्रीतः संसार रक्षः सदा नानावर्णधरो देवो नानापुष्पविभूषणः नन्दध्वजो ब्रह्मरूपो गिरिवासी गणाधिपः। श्रीधरो हरिः महाज्योतिर्महावीर्यो बलवांश्च बलोद्भवः भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्यः सुरदेवः सुरेश्वरः। अष्टमूर्तिधरो रुद्र इच्छामूर्तिः पराक्रमः महानागपतिश्चैव पुण्यकर्मा तपश्चरः दीनपो दीनपालश्च दिव्यसिंहो दिवाकरः हरभोक्ता सभोक्ता च हविर्भोक्ता परोपरः। मंत्रदो ज्ञानदाता च सर्वदाता परो हरिः परर्धिः परधर्मा च सर्वधर्मा नमस्कृताः क्षमादश्च दयादश्च सत्यदः सत्यपालकः कंसरिः केशिनाशी च नाशनो दुष्टनाशनः। प्रीतिदश्चैव परमाः परपालकः जगद्धाता जगत्कर्ता गोपगोवत्सपालकः सनातनो महाब्रह्म फलदः कर्मचारिणां परमः परमानन्दः परर्धि परमेश्वरः। शरणः सर्वलोकानां सर्वशास्त्र परिग्रहः धर्मकृतिर्महाधर्मा धर्मात्मा धर्मबान्धवः मनः कर्ता महाबुद्धिर्महामहिमदायकः भूर्भुवस्व महामूर्तिः भीमो भीमा पराक्रमः।
सत्यमूर्तिः परात्परः विश्वकारो विश्वगर्वः सुरोहा च सुरेश्वरः भुवनेशः सर्वव्यापी भवेशः भवपालकः दर्शनीयश्चतुर्वेदः शुभङ्गो लोकदर्शनाः दर्शनीयश्चतुर्वेदः शुभङ्गो लोकदर्शनाः श्यामळः शान्तमूर्तिश्च सुशान्तश्चतुरोत्तमः सामप्रीतिश्च रुक्प्रीतिर्जजुषोऽर्थर्वणप्रियाः श्यामचन्द्रश्चतुर्मूर्तिश्चतुर्बाहुश्चतुर्गतिः जीवात्मा जननायकः मनश्चिन्त्यश्चित्तहारी मनोज्ञश्चापराधिकः ब्राह्मणो ब्रह्मजातीनामिन्द्रियाणां गतिः प्रभुः सम्भूतो विराट चैव सुरेश्वरः परात्परः परः पादः पद्मस्थः कमलासनः नानासन्देहविषयस्तत्त्वज्ञानाभिनिवृतः सर्वज्ञश्च जगद्बन्धुर्मनोजज्ञतकारकः मुखसम्भूत विप्रस्तु बाहुसम्भूत राजकः भरवैश्यपदो भूतः शूद्रो नित्योपनित्यकः जानीमानी वर्णदश्च सर्वदः सर्वभूष्टाः अनादिवर्णसन्देहो नानाकर्मोपरिस्थिताः श्रद्धादिधर्मसन्देहो ब्रह्मदेहः स्मृताननः सम्बरारिर्वेदापतिः
गुणाश्रयाः श्रीकृष्णो देवकी पुत्रो मुरारिर्वेणुहस्तकाः जगत्स्थायी जगद्व्यापी सर्वसंसारभूतिदाः रत्नगर्भो रत्नहस्तो रत्नाकर सुतपतिः कन्दर्परक्षकारी च कामदेव पितामहः कोटिभास्कर संज्योतिः कोटिचन्द्र सुशीतलः कोटिकन्दर्पलावण्यः काममूर्तिर्बृहत्तपः मथुरापुरवासी च द्वारिको द्वारिकापतिः वसन्तऋतुनाथश्च माधवः प्रीतिदः सदा श्यामबन्धुर्घनश्यामो घनाघना समद्युतिः अनन्तकल्पवासी च कल्पसाक्षी च कल्पकृत् सत्यनाथः सत्यचारी सत्यवादी सदस्थितः चतुर्मूर्तिश्चतुर्बाहुः चतुर्युगपतिर्भवः रामकृष्णो युगान्तश्च बलभद्रो बलोबली लक्ष्मीनारायणो देवः शालग्रामशिलप्रभुः समानश्चोदानव्यानौ तथैव च पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः यत्किञ्चित् दृश्यते लोके तत्सर्वं